ॐ दीपज्योतिर्परब्रह्मा दीपज्योतिर्जनार्दना दीपो हरतु मे पापं शुभं दीप नमोऽस्तु ते। चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत। ॐ ध्याये ध्यानार्थ अखंड दीप नारायणाभ्यो नमः। गन्धाक्षत पुष्पाणि समर्पयामि। ॐ श्री कर्मपात्री नमः। अखंड दीप नारायणाभ्यो नमः। गन्धाक्षत पुष्पाणि समर्पयामि। श्रीखण्डनं चन्दनं दिव्यं गन्धाद्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यतां। चन्दनं समर्पयामि। अक्षतामक्षन्नमेव दन्तशुक्रिया दोगतस्तोकनसुभानवो विपुरष्टुतिजोजानेन्द्रते हरिः नाभ्यायासीदन्तरिक्षगुंसेष्णो क्षमाव्रतदा भूमृतिसः श्रोत्रा तथा लोकान् कल्पयन्। नैवेद्यं समर्पयामि। ओम प्राणाय स्वाहा। पांच बार जल छोड़ेंगे। ओम प्राणाय स्वाहा, अपानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये उत्तर पुष्पम जलम समर्पयामि। द्रव्य अर्पण कर देंगे भोग के साथ में दक्षिणा। ॐ हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं दामुदे मां तस्मै देवाय हविषा विधेम। द्रव्यदक्षिणां समर्पयामि। उपरान्तिः गन्धाक्षतपुष्पाणि गृहीत्वा स्वस्ति वाचनं पठेयुः। हरिः ॐ। स्वस्ति न इन्द्र। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु बृहत्सवा मरुतः पृश्निमातरः शुभं यावानो विदथे कुर्मायाः। अग्निजिह्वामनवः सूरचक्षसो विश्वे नो देवा यवसागमन्मिहं। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येम क्षविजाग्रह स्थिरैरङ्गैर्दृष्टुवागुंसस्तानो विर्वसेमहि देवहितं यदायुः। सदमिन् शरदो अन्ति देवान् गदनानस्वर जरसन्दनूनां मावुरासुद्रविधरो भवन्ति मानो मद्यारीरिखदायुर्गन्तोः आदिर्गोरदिनिरन्तर्क्षमदिर्माद सविदा समुद्रः विश्वे देवा अदितिः पञ्चदनादिर्जातमदिर्जातमं द्यौः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यदो यदः समीहसे ततो नो अभयं गुरो सन्नः गुरुप्रजाभ्यो भयन्नः पशु।